एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। अत पूर्वाङ्गपूजा अनुज्ञा। ऋद्ध्यास्महव्येर्नमसोपसद्य मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः। पवित्रं धृत्वा नमः सदसे नमः सदसस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै। अशेषे हे परिषत् भवत्पादमूले मया समर्पिताम् इमां सौवर्णीं यत्किञ्चित् दक्षिणाम् यथोक्तदक्षिणामिव स्वीकृत्य अस्य यजमानस्य सकुटुम्बस्य सर्वाभीष्टसिद्ध्यर्थं महागणपति हवनकर्म कर्तुं योग्यतासिद्धिमनुग्रहान। योग्यतासिद्धिरस्तु। अत विघ्नेश्वर पूजा। दर्भेष्वासीनः दर्भान्धारयमाणः प्राणानायम्य ममोपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वर पूजां करिष्ये। अपौपस्पृश्य अस्मिन् हरिद्राबिम्बे श्री विघ्नेश्वरं ध्यायामि आवाहयामि आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि गन्धान् धारयामि अक्षतान् समर्पयामि पुष्पैः पूजयामि। ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ फालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ सिद्धिविनायकाय नमः ॐ महागणपतये नमः। नानाविध परिमल पत्रपुष्पाणि समर्पयामि। महागणपतये नमः धूपमाग्रापयामि। महागणपतये नमः दीपं दर्शयामि। महागणपतये नमः नैवेद्यं निवेदयामि।
महागणपतये नमः कर्पूरनीराजनं दर्शयामि महागणपतये नमः समस्तोपचारपूजान् समर्पयामि वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरो अथ संकल्पः शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतः खण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये नाम संवत्सरे अयने ऋतौ मासे पक्षे शुभतिथौ वासरयुक्तायां नक्षत्रयुक्तायां शुभयोग शुभकरण सकलविशेषण विशिष्टायाम् अस्यां शुभतिथौ ममोपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् अस्य यजमानस्य सकुटुम्बस्य क्षेमस्थैर्य वीर्यविजय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् चिन्तित मनोरथफल अवाप्त्यर्थम् परैः कृत करिष्यमान मंत्र यंत्र तंत्र आभिचार विषचूर्ण प्रयोग आकर्षण वशीकरण मोहन स्तंभन उच्चाटन बंधनादिजनित सकल उपद्रव निवृत्त्यर्थं नवांश दशांश द्वादशांश त्रिंशांश षष्ट्यंशादिवशात् दिवाकर सुधाकर महीसुत शशीसुत गुरुवर भृगुसुत शनैश्चर सफणिद्वय आदित्यादि नवग्रह देवता प्रसादेन सर्वारिष्ट निरसनार्थं हितदृष्टि अहितदृष्टि परदृष्टि सर्पदृष्टि वंचकदृष्ट्यादि सकल दृष्टि बाधा निवृत्त्यर्थं हितशत्रु अहितशत्रु स्नेहशत्रु अंतःशत्रु बहिःशत्रु सकल शत्रुबाधा उपशमनार्थं गृहे विद्यमानानां सुमंगलीनां पतिशुश्रूषापूर्वकं दीर्घसौमांगल्य अवाप्यर्थं यौवनस्त्रीणाम् उचितकाले मनोरथपूर्वकम् अनुरूपवरप्राप्त्यर्थं बालकबालिकानां सरस्वती कटाक्षलहरी विशेषेण सकल विद्यापारंगता सिद्ध्यर्थं सूर्य इव तेजोभिवृद्ध्यर्थं चंद्र इव कलाभिवृद्ध्यर्थं कुबेर इव शंखनिधि पद्मनिधि सहितम् अष्टैश्वर्य प्राप्त्यर्थम् अस्य यजमानस्य राजद्वारे सर्वकार्येषु आनुकूल्यता सिद्ध्यर्थम्
अस्य देवदेवस्य महादेवस्य सुतस्य अकार उकार मकार ओंकार प्रणवाकार स्वरूपस्य सृष्टि स्थिति संहार तिरोभाव अनुग्रह पंचकृत्यपरायणस्य मूषिकवाहनस्य चारुपिङ्गलमूर्तिकस्य मोदकप्रियस्य श्रीमहागणपतेः परिपूर्णकटाक्षेण सकलकार्येषु विघ्ननिरसनार्थं महागणपतिहवनकर्म करिष्ये। अपौपस्पृश्य श्रीविघ्नेश्वरं यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च। अस्मिन् महागणपति होमकर्मणि सकलकर्म कर्तुम् आचार्यं त्वां वृणे। अत पुण्याहवाचनम् अस्मिन् महागणपति होमकर्मणि सर्व उपकरणशुद्ध्यर्थम् आत्मशुद्ध्यर्थं शरीरशुद्ध्यर्थं पूजाद्रव्यशुद्ध्यर्थं शुद्ध्यर्थ शुद्धिपुण्याहं वाचयिष्ये। पुण्याहे चतुरो ब्राह्मणान् तोषयिष्ये। स्वामिनः मनस्समाधीयताम् समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्नास्मः भवद्भिरनुज्ञातः पुण्याहं वाचयिष्ये। वाच्यता पुण्याहं भवन्तो ब्रुवन्तो पुण्याहमस्तु वृद्धिं भवन्तो ब्रुवन्तो वृद्ध्यता वृद्धिः समृद्धिः अस्तु शिवं कर्म अस्तु शान्तिः अस्तु तुष्टिः अस्तु पुष्टिः अस्तु अविघ्नम् अस्तु आयुष्यम् अस्तु आरोग्यम् अस्तु धनधान्यसमृद्धिः अस्तु गोब्राह्मणेभ्यः शुभम् भवतु ऐशान्यां बहिर्देशे अरिष्टनिरशनम् अस्तु आग्नेयां यत्पापं तत्प्रतिहतम् अस्तु सर्वशोभनम् अस्तु सर्वाः सम्पदः सन्तु ॐ शान्ति शान्ति शान्तिः। इमं मे वरुणश्रुधेहमद्याच मृडय त्वामवस्युराजके तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह भोद्युरुषगुं समानायुप्रबोधिः। अस्मिन् कुम्भे सकलतीर्थाधिपतिं भगवन्तं वरुणं ध्यायामि वरुणमावाहयामि। वरुणाय नमः सकलाराधनैस्वर्चितम्। पुण्याह जपकर्मणि सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ दधिक्राविण्डो अकारिषं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्पन आयोगं तितारिटत् आपोहिष्टामगो भुवस्तान ऊर्जे दधातना महेरणारचक्षते यो वः शिवतपोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गपामभोजस्य क्षयालजिन्वता आपो जनयता जनः हिरण्यवर्णाश्युजः पावकायासु जातः कश्यपोजास्मिन्द्रः अग्नीया गर्भं दधिरे विरूपास्तान आपः सर्गस्यो न भवन्तो यासागं राजा वरुणो याति मध्ये सत्यानृते अपपश्यन् जनानाम् मधुश्चुरस्सुजयोजाः पावकास्तान आपः सर्गस्यो न भवन्तो यासां देवादिविगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं वयसोन्दन्ति शुक्रास्तान आपः सर्गस्यो न भवन्तो शिवेन वाचक्षुषा पश्यता पश्यवया तनुवोपस्पृशतत्त्वचं मे सर्वागुम् अग्निगुम् रक्षुसदो हुवे भोपरिवर्चो बलवोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोदास पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतोगुं मृड यत्ते पवित्रमर्चिषि अग्ने वितदमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण तवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वे स्तनुवो वीतपृष्ठाः
तया पतन्तः सदमाद्येषो वयज्ञस्यावपतयोरयेनाम् वैश्वानरो रश्मिभिर्वा पुनातो वातः प्राणेन शिरोमयो भूः या वा पृथिवी पयसापयोभिः ऋतावरी यज्ञिने मा पुनीताम् मृगद्भिः सवितस्त्रुभिः वरिशिष्ठैर्देवमन्मभिः अग्ने नक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गजः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतकम् रसम् सर्वकम् सभूतमस्ताति सुदितम् वादरिष्वना पावमानेर्य अध्येति ऋषिभिः संहृतकम् रसम् तस्मै सरस्वती दुहे क्षीरकम् सर्पिर्मधूदकम् पावमाने स्वस्तयनीः सुदुघाहि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकम् हितम् पावमानेर्दिशन्तु नः इमम् लोकमथो अमुम् कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुघाहि धृतश्च्युतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम् शताद्यामगम् हिरण्मयम् तेन ब्रह्मविदा वयम् भूतम् ब्रह्म पुनीमहे इन्द्रः सुनेते सह मा पुनातो सोमः स्वस्त्या वरुणः समीच्या यवो राजा प्रभृणाभिः पुनातु मा जातवेदामोद्ययन्त्या पुनातो भूर्भुवः सुवः तच्छैयोरावृणीमहे गातुम् यज्ञाय धातुम् यज्ञपदये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् छन्दा अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेणमानो वरुणेह भाद्युरशकम् समानायुप्रमोदीः अस्मात् कुम्भात् वरुणम् यथास्थानम् प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च पुण्याहजलेन यजमानः आत्मानं पूजाद्रव्याणि च प्रोक्ष्य अथ अग्निप्रतिष्ठा स्थण्डिलं कल्पयित्वा द्वाभ्यां दर्भाभ्यां प्राचीरुदीचीश्च तिस्रस्तिस्रो रेखा लिखित्वा अद्भिरवोक्ष्य शकलं नैऋत्यां निरस्य उपस्पृश्य भूर्भुवस्सुवरो इत्यग्निं प्रतिष्ठाप्य अग्निधारणपात्रे अक्षतानद्भिश्च सेचयित्वा अवोक्षणतोयशेषं प्रागुत्सिच्य प्राक्तोयम् अन्यन्निधाय अग्निमिध्वा प्रज्वाल्य प्रागग्रैरुदगग्रैश्च दर्भैः अग्निं परिस्तृणाति उत्तरेणाग्निं दर्भान् संस्थीर्य तेषु द्वन्द्वं यञ्चि पात्राणि प्रयुनक्ति दर्वीम् आज्यस्थालीं प्रोक्षणीपात्रं प्रणीतापात्रम् इतरदर्वीम् इद्मं च साधयित्वा समावप्रच्छिन्नाग्नौ दर्भौ प्रादेशमात्रौ पवित्रे कृत्वा उपस्पृश्य अद्भिरनुमृज्य सपवित्रेण पाणिना पात्राणि संमृश्य प्रोक्षणीपात्रमादाय पश्चिमपरिस्तरणाद् बहिः दर्भेषु निधाय सपवित्रे प्रोक्षणीपात्रे अक्षतैः सह आसिच्य प्राचीस्तृरुत्पूय पात्राण्युत्तानानि कृत्वा इद्मग्रन्थिं विस्रस्य सपवित्रेण पाणिना सर्वाभिः अद्भिः त्रिः प्रोक्ष्य प्रोक्षणे पात्रं दक्षिणतो निधाय प्रणीतापात्रमादाय
पूर्ववत् अक्षतैः सह अप आसिच्य प्राचीस्तुरुत्पूय समं प्राणैर्हृत्वा उत्तरेणाग्निम् दर्भेषु साधयित्वा दर्भैः प्रच्छाद्य वरुणाय नमः सकलाराधनैः स्वर्चितम्। अस्मिन् महागणपति होमकर्मणि ब्रह्माणं त्वां वृणे ब्रह्मणे नमः सकलाराधनैः स्वर्चितम्। आज्यं विलाप्य उदीचोऽङ्गारान् निरोह्य तेष्वाज्यमधिश्रित्य ज्वलता तृणेनावद्योत्य द्वे दर्भाग्रे प्रच्छिद्य प्रक्षाल्य प्रत्यस्य त्रिः पर्यग्निकृत्वा उदगोद्वास्य अङ्गारान् प्रत्योह्य उदकग्राभ्यां पवित्राभ्यां पुनराहारं त्रिरुत्पूय पवित्रग्रन्थिं विश्रस्य अप उपस्पृश्य प्रागग्रमग्नौ प्रहरति येन जुहोति तदग्नौ प्रतितप्य दर्भैः संमृज्य पुनः प्रतितप्य प्रोक्ष्य निधाय दर्भानद्भिः संस्पृश्य अग्नौ प्रहरति परिधीन् परिदधाति स्थविष्टो मध्यमः अनीयान्द्राघीयान् दक्षिणार्ध्यः अनिष्टो ग्रसिष्ठ उत्तरार्ध्यः मध्यमं परिधिमुपस्पृश्य आघारसमिधौ ऊर्ध्वाग्रे दक्षिण उत्तरश्चापि दधाति परिषिञ्चति अदितेनुमन्यस्व अनुमतेनुमन्यस्व सरस्वतेनुमन्यस्व देवसवितः प्रसुव अग्नेर्ध्यानं कुर्यात् चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरवीति महो देवो मर्त्यागुम् आविवेश एष हि देवः प्रदिशो नु सर्वाः पूर्वो हि जातः स भूगर्भे अन्तः स विजायमानः स जनिष्यमानः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः प्राङ्मुखो देव हे अग्ने अभिमुखो भव अग्न्यलङ्करणम् इन्द्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः सोमाय नमः ईशानाय नमः अग्नये नमः आत्मने नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः इद्ममाज्येनाभ्यज्य अस्मिन् महागणपति होमकर्मणि ब्रह्मन् इद्ममाधास्ये ॐ आधत्स्व इतरदर्व्य आज्यवादाय प्रजापतिं मनसा ध्यायन् स्वाहा प्रजापतये नमः प्रधानदर्व्या आज्यं गृहीत्वा स्वाहा इन्द्राय नमः अग्नये स्वाहा अग्नये नमः सोमाय स्वाहा सोमाय नमः ॐ भूर्भुवः सुवः स्वाहा प्रजापतये नमः।